परिदयः सप्त समित कृताः देवाय यज्ञन्तन्वानाः अवत्नन् पुरुषं पशुं संयज्ञं बर्हिषि प्रोक्षन्नो पुरुषं जातमक्रतः तेन देवाय जन्ता आध्यार्षयस्ये तस्मादिघ्ना सर्वहुतः अजः सामानि जग्निरे चन्दागुं स जग्निरे तस्मादु यजस्तस्मादजायत तस्मादस्वाजायन्त एके च भयादः कौ बाहो कापूरो पादावुच्यते ब्राह्मणो अस्य मुखमासीत् बाहुराजन्यकृतः पूरो ततस्य यद्वैश्याः अल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीराः नामानि कृत्वापि वदनु यदास्ते जाता पुरस्ताधिमुदा जहार चक्रप्रविद्वान् प्रतिदस्य तस्राः तमेवं विद्वान् अमृतैः भवति नान्यपन्ना विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः आतपति यो